द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ताये भक्ता स्वां पर्युपासते एचाम्यक्षरमव्यक्तं तेषां के योगवित्तमा। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेता ते मे युक्ततमा मता। एकक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते श्रद्धया सर्वत्र समचिन्त्यं च कूटस्थमचलं ध्रुवं तन्नियम्येद्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रता। क्लेशो हि कतरस्तेषाम् अव्यक्ता सप्तचेतसा अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। एतु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्येनैव योगेन मां ध्यायन्त उपासते श्रेयो केषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्था मय्यावेचितचेतसां मय्येव मन आदत्स्व न हि बुद्धिर्निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः अत चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागः मदात्तमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागः ततः कुर्यात्मावान् श्रेयो हि ज्ञानाभ्यासात् ज्ञानात् ज्ञानं विशिष्यते ज्ञानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम्।